श्री दुर्गा स्तोत्रम्। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां। विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारार्णवतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां। विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारार्णवतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां। विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारार्णवतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां। विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारार्णवतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां। विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारार्णवतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम्।
सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं यो इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं यो इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं यो इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं यो इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं यो इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां
प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां। विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां। विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां। विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां। विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां। विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह। दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां।
मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं यो इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं यो इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं यो इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं यो इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह दुर्गा शिवां शान्तिकरी ब्रह्माणीं ब्रह्मणः प्रियां सर्वलोकप्रणेत्रीं च प्रणमामि सदा शिवां मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिका प्रणमाम्यहम् सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुन्मितां प्रणमामि सदा उमां विन्ध्यस्तां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम् ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसारारणौतारिणीं यो इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः न मुक्तः सर्वपापेस्तु मोदते दुर्गया सह इति श्री शिवरहस्ये श्री दुर्गा स्तोत्रं सम्पूर्णम्।